ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। तत्र तस्मिन् प्रथमे पाठे अस्माभिः आकारान्तस्त्रीलिङ्गानां शब्दानां पठनविषये आरम्भः कृतः। ह्रस्व अकारान्ताः स्त्रीलिङ्गे शब्दाः न भवन्ति इति कृत्वा तत्र आकारान्तात् स्त्रीलिङ्गशब्दादेव अस्य अजन्तस्त्रीलिङ्गशब्दस्य आरम्भः ग्रन्थकारेण कृतः। रमा इति प्रथमः शब्दः गृहीतः। तस्य रमा रमे रमाः इत्यादीनि रूपाणि अस्माभिः साधितानि। किञ्च तत्र द्वितीया प्रथमा अपि च द्वितीया या विभक्तिः तस्याः द्विवचने औ स्थाने शि इति आदेशः भवतु, तदनन्तरं गुणादिकं विधाय रमे इति रूपं सिद्धं भवतु। तदर्थं तत्र औङ आपः इति सूत्रम् अस्माभिः पठितम्। तत्र आवन्तात् अङ्गात् परस्य औङः शी स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। ततश्च मूले उक्तम् औङ् इति औकारविभक्तेः संज्ञा भवति, प्राचां संज्ञा भवति। आङ्गोनास्त्रियाम् इत्यत्रापि उक्तं। ततः नैव आङ्गोनास्त्रियाम् इत्यत्र तु नाम टा इत्यस्य न इति तत्र नाम भवति। इदं तु अत्रैव उच्यमानं वर्तते, अत्रैव उक्तं। ततः रमे इति रूपं साधितं, बहुवचने रमाः इति साधितं। ततश्च सम्बुद्धौ च इति सूत्रम् अग्रिमम् अस्माभिः पठितं। तत्र आपः एकारः स्यात् सम्बुद्धौ इति तस्य अर्थः दृष्टः। ततश्च रमासु इत्यवस्थायां सम्बोधने रमा इत्यत्र आकारस्य एकारः रमेषु एङ्घ्रस्वा सम्बुद्धे इत्यनेन सम्बुद्धे लोपः तत्र दृष्टः। हे रमे इति रूपं साधितं। द्विवचने हे रमे इत्येव, बहुवचने च हे रमाः इति रूपं साधितं। रमा रमे रमाः इत्यादीनि अन्यानि अपि रूपाणि साधितानि। तृतीया विभक्तेः एकवचने तु स्त्रीत्वाभावान् नत्वाभावः एषा पङ्क्तिः तृतीया विभक्तेः एकवचनेन, परन्तु द्वितीया विभक्तेः बहुवचने। नाम तस्मात् छसो नः पुंसि इत्यनेन नत्वं न भवति इति पठितं। तदनन्तरम् आङि चापः इति सूत्रं पठितम्। आङि ओसि च परे आवन्तस्य अङ्गस्य एकारः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। तत्र आङ् इति प्राचां संज्ञा भवति इति पठितमासीत् अस्माभिः आङ्गोनास्त्रियाम् इत्यत्र। तर्हि तादृशे आङि नाम टा प्रत्यये परतः ओसि च परतः आवन्तस्य अङ्गस्य एकारः स्यात् इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। ततः तत्र रमया रमाभ्यां रमाभिः इत्यादीनि अपि रूपाणि साधितानि। तदनन्तरं चतुर्थी विभक्तिः एकवचनं च। तत्र याडागमविधायकं सूत्रं स्त्रीलिङ्गे याडापः इति पठितं। स्त्रीलिङ्गे अपि आबन्तात् परतः विद्यमानस्य ङिद्वचनस्य याडागमः स्यात् इति
तस्य अर्थः अस्माभिः दृष्टः। ततश्च वृद्धिरेचि नाम वृद्ध्यादिकं विधाय रमायै इति रूपं साधितं। पञ्चम्यां षष्ठ्यां च रमायाः इत्येव रूपं साधितं। तत्र रमयोः इत्यपि प्रयोगः दृष्टः षष्ठी द्विवचने, सप्तमी द्विवचने च। ततश्च तत्र रमाणाम् इति रूपम् अपि साधितं। रमायां, रमयोः, रमासु इत्यादीनि सर्वाणि अपि रूपाणि रमाशब्दस्य अस्माभिः साधितानि। ततः तत्र सर्वनाम्नस्याढ्रस्वश्च इति सूत्रान्तरं पठितम्। नैव, इदं तु पठनीयम् अस्ति। एतावत्पर्यन्तमेव अस्माभिः पठितं गतपाठे। गतपाठस्य च अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। न च विभक्तौ इति मस्य नेत्वं, नाम न च इति न विभक्तौ इति मस्य नेत्वं, नाम न विभक्तौ तु स्म इत्यनेन मकारस्य इत्थं न क्व सप्तमी विभक्तेः एकवचने यदा ङेः आमादेशः क्रियते। समीचीनं। तदनन्तरं सर्वनामशब्दानां व्यवस्थायाः कथनात् पूर्वम् अवतरणिका रूपा या पङ्क्तिः उक्ता अथवा अवतरणिका भूता या पङ्क्तिः उक्ता, तस्याः किञ्चित् आरम्भः कृतः। तत्र उक्तं सर्वशब्दाट्टापि सर्वाशब्दः सः अपि प्रायेण रमावत्, नाम सर्वा इति शब्दः अपि रमाशब्दवदेव भवति। ङित्सु तत्र याडापः प्राप्ते, नाम तदेव ङित्सु याडापः इति प्राप्ते, नाम याडापः इति सूत्रस्य इति सूत्रे प्राप्ते अथवा इति सूत्रस्य प्राप्तौ सत्याम् इति तत्र उक्तम्। ततश्च एतावान् भागः अस्माभिः गते पाठे पठितः। इदानीं तावत् अस्य अजन्तस्त्रीलिङ्गप्रकरणस्य द्वितीयः पाठः अग्रे आरब्धः भवति। तस्मिन् द्वितीये पाठे अस्माभिः सर्वाशब्दे विशिष्टां व्यवस्थां वक्तुम् अग्रे सूत्रमत्र पठिष्यते, परन्तु तस्य सूत्रस्य यतः अपेक्षा अस्ति तावत्पर्यन्तं वयं सर्वाशब्दसम्बन्धीनि रूपाणि अत्र वदामः। सर्वा, सर्वे, सर्वाः, यतः रमावदेव रूपाणि भविष्यन्ति इति उक्तं खलु। सर्वा, सर्वे, सर्वाः, हे सर्वे, हे सर्वे, हे सर्वाः इति सम्बोधनप्रथमं। ततश्च सर्वां, सर्वे, सर्वाः इति द्वितीया। सर्वया, सर्वाभ्यां, सर्वाभिः इति च तत्र तृतीया भवति। चतुर्थ्यां तत्र अस्ति विशेषः। तदेव तत्रैव कथयति ङित्सु, नाम ङित् प्रत्ययाः चतुर्थीविभक्तेः एकवचनादेव खलु आरब्धाः भवन्ति। अतः तेषु ङित्सु याडापः इति प्राप्ते आपः परस्य ङिद्वचनस्य याडागमः स्यात् इति खलु तस्य अर्थः अस्माभिः दृष्टः। परन्तु याडागमः अत्र नापेक्षितः। याडागमः अत्र नापेक्षितः इत्यतः कृत्वा एव तत्र अग्रे सूत्रम् आरभ्यते। सूत्रं वर्तते एवं सर्वनाम्नस्याढ्रस्वश्च इति। तत्र सर्वनाम्नः इति प्रथमं पदं भवति। तदिदं पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं पदं भवति सर्वनाम्नः। ततश्च द्वितीयं पदं भवति स्याट्। स्याट् इत्यपि प्रथमान्तं भवति। ह्रस्वः इत्यपि प्रथमान्तं पदं भवति। च इति तु अव्ययं भवति। समीचीनं। तत्र
व्याख्याता कथयति याडापः इत्यतः आपः इति पञ्चम्यन्तम् अनुवृत्तम्। आपः इति पञ्चम्यन्तस्य तत्र अनुवर्तनं भवति इति। तेन सर्वनाम्नः इत्येतद् विशेष्यते। नाम यत् पञ्चम्यन्तं वर्तते तेन सह सर्वनाम्नः इत्येतद् विशेष्यते, अतः तदन्तविधिः भवति इति। समीचीनं। ततः अग्रे घेर्ङिति इत्यतः ङिति इति अनुवृत्तं षष्ठ्या विपरिणम्यते इत्युच्यते। तत्र ङिति इति सप्तम्यां वर्तते, परन्तु अत्र षष्ठीं विभक्तिं स्वीकृत्य आगच्छति तत्पदम् इति भावः। स च अयं विभक्तिविपरिणामः अस्माभिः ग्रन्थस्य आरम्भात् श्रूयमाणः वर्तते। तत्र नूतनः एषः विषयः इति नास्ति। अस्तु, कथयति नाम सरलीकृत्य व्याख्याता सूत्रार्थं कथयन् अस्ति। ततश्च आवन्तात् सर्वनाम्नः परस्य, नाम आवन्तात् सर्वनाम्नः परस्य ङितः स्यात् स्यात् इत्यर्थः। नाम तादृशसर्वनामसंज्ञकः शब्दः यः आवन्तः भवति तस्मात् परतः यः ङित् प्रत्ययः अस्ति अथवा ङित् स्वादिः कश्चन वर्तते, सुऔजस् इत्येतेषु यदि कश्चन वर्तते तर्हि तस्य स्याड् आगमः भवति। पूर्वं याट् इति आगमः कृतः, अधुना स्याट् इति आगमः भवति। कथयति अग्रे टित्वात् आद्यवयवः। स्याटि टकारः इति संज्ञकः वर्तते, अतः स्याट् टित् वर्तते। स्याट् टित् वर्तते इति कृत्वा तत्र तस्य आद्यवयवत्वेन आगत्य तिष्ठति सः, यस्य ङितः उक्तः। अग्रे कथयति ह्रस्वश्चेति वाक्यान्तरं। नाम सूत्रे एतावता व्याख्यात्रा सर्वनाम्नः स्याट् इति एतावतः अर्थः उक्तः वर्तते। ह्रस्वश्च इति वाक्यान्तरं वर्तते। तत्र सूत्रे सन्धिवशात् स्याड्ह्रस्वश्च इति श्रूयमाणं वर्तते। समीचीनम्। अग्रे कथयति आपः इति अनुवृत्तम् आवर्तते। यस्य आपः इत्यस्य अत्र अनुवर्तनं जातं वर्तते तस्य अनुवर्तनं यस्य जातं वर्तते तस्य आवर्तनम् अत्र भवति। एवं खलु? नाम तद् द्विः अत्र उच्चार्यते, द्विः अत्र पठ्यते। कथयति षष्ठ्यन्ततया च विपरिणम्यते, तस्य षष्ठ्यन्ततया विपरिणामः भवति। समीचीनं। कस्य आवृत्तस्य, नाम पुनः यः अत्र एकवारम् इतोपि आपः इति पठ्यते तस्य अयञ्च आवर्तनप्रकारः सूत्रार्थस्य अपेक्षितस्य सूत्रार्थस्य निर्माणाय अस्माभिः अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रादारभ्य अवलोक्यमानम् अस्ति। समीचीनं। ततः कथयति नाम षष्ठ्यन्ततया च विपरिणम्यते, तच्च ह्रस्व इत्यत्र अन्वयति। ह्रस्वः इत्यत्र तस्य अन्वयः भवति, सम्बन्धो भवति इति भावः। ततः आपः स्थाने ह्रस्वो भवति इति अर्थः। नाम यस्मात् आपः परतः विद्यमानस्य ङितः स्याट् इति आगमः उक्तः, सः यः आप् वर्तते अथवा सः आवन्तः यः शब्दः वर्तते तस्य यः आप् वर्तते तस्य स्थाने ह्रस्वः भवति। नाम सः दीर्घः यदि वर्तते तर्हि ह्रस्वत्वेन तस्य श्रवणं भवति इति भावः। तदाह आवन्तादिति। नाम एतावत् सर्वं विचारं मनसि कृत्य अनुवृत्त्यादिकञ्च सम्यक् परिशील्य ततः परम् आह कथयति आवन्तात्, नाम सूत्रार्थं मूले कथयति। किं कथयति पश्यन्तु। आवन्तात् सर्वनाम्नः परस्य ङितः स्याट् स्यात्, ङितः स्याडागमः स्यात्,
स्यात् अर्थात् भवति। आपश्च ह्रस्वः, स्यात् स्यात् अर्थात् भवति इति न भवेत् इति तत्र लिङ्गः प्रयोगः अस्ति। आपश्च ह्रस्वः, अपि च आप् यः वर्तते तस्य च ह्रस्वः भवति इति भावः। समीचीनम्। याटोपवादः, व्याख्याता कथयति याटोपवादः इति अग्रे कथयति। कथमपवादः अस्ति इति कथयति। येन नाप्राप्तिन्यायादिति भावः, येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः इति न्यायं पुरस्कृत्य अयम् अपवादः भवति इति भावः। अयञ्च न्यायः तत्र अनेकांश सर्वस्य ङिच्च इत्यादीनां सूत्राणां पठनवेलायां मूले एव अस्माभिः विस्तरेण स्फुटीकृतः। समीचीनं। ततः तत्र चतुर्थी विभक्तेः एकवचने सर्वस्यै इति रूपं साध्यते। कथयति व्याख्याता, सर्वा ए इति स्थिते स्यात्, ङित्कः अस्ति अत्र ए, यः मूलतः ङे इत्येवं रीत्या श्रुतः अस्माभिः, तत्र विद्यमानस्य ङकारस्य इति संज्ञा भवति ए इति अवशिष्यते। अतः अस्य ङितः एकारस्य स्याडागमः। एवं खलु, का स्थितिः? सर्वा स्या ए। कथयति वकारादाकारस्य ह्रस्वश्च, नाम सर्वा इत्यत्र वकारानन्तरं यः आ वर्तते, आपः यः आ वर्तते तस्य स्थाने तत्र ह्रस्वः वर्णः भवति अ इति। का स्थितिः जायते? सर्व या ए, नैव सर्वस्या ए। ततः कथयति वृद्धिरिति भावः, नाम वृद्धिरेचि इत्यनेन वृद्धिः भवति। सर्वस्यै मेलनेन सर्वस्यै इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः अनन्तरं तत्र तत्र सर्वस्यै इति एकं रूपं साधितं खलु द्विवचने। चतुर्थी विभक्तिः अस्ति खलु, चतुर्थी द्विवचने सर्वाभ्याम् इति रूपं, बहुवचने भ्यस् प्रत्ययः भवति, सर्वाभ्यः इति रूपं भवति। पञ्चमी विभक्तेः एकवचनस्य, षष्ठी विभक्तेः च एकवचनस्य रूपं मूले दत्तं वर्तते, सर्वस्याः सर्वस्याः इत्येवम् उक्त्वा। कथयति सर्वस्याः इति अग्रे कथयति ङसि ङसोः सर्वा अस् इति स्थिते स्यात्, उभयत्र स्थितिः समाना। का स्थितिः जायते तर्हि? सर्वा स्या अस्। कथयति आपो ह्रस्वः, नाम एतेन एव सूत्रेण सर्वनाम्नस्य ह्रस्वश्च इत्यनेन सूत्रेण आकारस्य ह्रस्वः, सर्वा इति आसीत् तत्र आ अन्ते, तस्य अ भवति, सर्व स्या ए। सवर्णदीर्घः इति भावः, ततः सवर्णदीर्घः नाम अकस्सवर्णदीर्घः इत्यनेन सवर्णदीर्घः भवति, सर्वस्यास्, सस्य ऋत्वविसर्गे सति सर्वस्याः इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः अग्रे कथयति आम्, तत्र पञ्चमी विभक्तेः द्विवचनस्य अपि रूपं भ्यामि सति सर्वाभ्याम् इत्येव पूर्ववदेव, बहुवचने अपि पूर्ववदेव, नाम चतुर्थी बहुवचनवदेव, किं सर्वाभ्यः षष्ठ्याः एकवचने तु सर्वस्याः इति पञ्चमी विभक्तिवदेव रूपं भवति। समीचीनम्। द्विवचने सर्वयोः इति रूपम् अग्रे वक्ष्यते। षष्ठी द्विवचने सप्तमी द्विवचने च सर्वयोः, तत्र ओस् इति परतः भवति। एवं खलु, तर्हि ओसि परतः आङिचापः इत्यनेन सूत्रेण आकारस्य एकारः भविष्यति। सर्वे ओस्, तदनन्तरम् अयादेशः सर्वै ओस्, सर्वयोस्, सस्य ऋत्वविसर्गे सति सर्वयोः इति रूपं तत्र सिद्धं भवति।
समीचीनं। ततः तत्र अग्रे कश्चन विचारः अत्र आरभ्यमाणः वर्तते। कथयति पश्यन्तु, नाम षष्ठी बहुवचने अत्र कश्चन विचारः अस्ति। व्याख्याता तत्र आरम्भं करोति, व्याख्याता आरम्भं करोति, ननु आबन्तस्य सर्वाशब्दस्य, नाम यः सर्वाशब्दः वर्तते आकारान्तः तस्य सर्वादिगणे पाठाभावात्, नाम सर्वादिगणे अयं शब्दः न पठितः इति कृत्वा कथं सर्वनामत्वम्, एवं किल। सर्वादिगणे तु कः शब्दः पठितः, तत्र तु केवलः सर्व इति शब्दः पठितः। सर्वा इति शब्दः न दृश्यते खलु तत्र, एवं खलु। तर्हि तस्य सर्वनामत्वं कथं? सर्वनामत्वं यदि नास्ति तर्हि सर्वनाम्नस्याढ्रस्वश्च इत्यस्यापि तत्र प्रवृत्तिः कथं स्यात्? कथं सर्वनामत्वम् इत्यत आह, नाम सर्वनाम्नस्याढ्रस्वश्च इत्यपि न स्यात्, अन्यानि अपि सर्वनामत्वम् आदाय प्रवर्तन्ते यानि कार्याणि तानि अपि अत्र न प्रवर्तेरन् इत्यस्ति भावः। समीचीनं। तर्हि तत्र उक्तम् एकादेशस्येति, मूले पश्यन्तु किमुक्तम्, एकादेशस्य पूर्वान्तवत्वेन ग्रहणात् आमिसर्वनाम्नः इति सुट्। तत्र आमिसर्वनाम्नः सुट् इति सूत्रं सर्वेषाम् इत्यत्र खलु पठितम् अस्माभिः, वा न वा? तर्हि तत्र आमिसर्वनाम्नः सुट् इत्यस्य अर्थं यदि वयं स्मरामः तर्हि तत्र उच्यते अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य आमः सुडागमः स्यात् इति। अवर्णान्तात् परस्य इत्युच्यते। समीचीनं। तर्हि अवर्णान्तात् परस्य इत्यस्ति उच्यमानं। तर्हि तस्मात् परतः कथं वा स्त्रीलिङ्गे आमः सुडागमः स्यात् नुटं प्रबाध्य, एवं किल। यतोहि अवर्णान्तत्वम् अस्य नास्ति, अस्य तु आवरणान्तत्वम् अस्ति। अपि च आवन्तः एषः शब्दः सर्वादिगणेन पठितः वर्तते, एवं खलु। सर्वादिगणे अपि न पठितः, ततः अकारान्तोऽपि नास्ति, एषः तु दीर्घाकारान्तः वर्तते, अतः कथं वा अत्र सुट् स्यात्? तस्य उपायः अत्र कथितः वर्तते। एकादेशस्य पूर्वान्तत्वेन ग्रहणात्। तत्र भवन्तः सम्यक्तया पठितवन्तः सन्ति, तां व्यवस्थां जानन्ति अपि। अन्तादिवच्च इति योऽयमेकादेशः सः पूर्वस्यान्तवत् स्यात् परस्य आदिवत् स्यात्, एवं खलु। तत्र सर्व टापः आ अवशिष्यते। सर्व आ इत्यवस्थायां सवर्णदीर्घः भवति। सर्वा नाम सर्व इत्यत्र यः अ वर्तते, टापः च यः आ वर्तते, तयोः द्वयोः एकादेशः आ इति भवति। सः पूर्वस्य अन्तवद् भवति। पूर्वस्य अन्ते कः भवति? अ भवति, तद्वद् भवति, नाम ह्रस्ववत् भवति इति भावः। तदा पूर्वान्तवद्भावमाश्रित्य एषः इदानीम् अकारान्तोऽपि वर्तते सर्वाशब्दः। अतः पूर्वान्तत्वेन ग्रहणात् आमिसर्वनाम्नः इति सुट्, नाम आमिसर्वनाम्नः इत्यनेन सुट् भवति इति भावः। तत्र व्याख्याता कथयति, पश्यन्तु अग्रे। वकाराद् आकारस्य आपश्च योऽयमेकादेशः सवर्णदीर्घः, नाम सर्व आ इत्यनयोः मध्ये यः सवर्णदीर्घः जायते। समीचीनं। तस्य इत्यर्थः।
तस्य पूर्वान्तवत्वेन अत्र ह्रस्वत्वमेव उच्यते इति भावः। कथयति ननु एकादेशनिष्पन्नस्य आकारस्य पूर्वान्तत्वे आप्त्वव्याघात् आप्त्वव्याघातात् नाम अस्य आप्त्वं यद् वर्तते तस्य व्याघातत्वं तु न जातं खलु। आप्तं नाम तस्य आप्तत्वं तु वर्तते खलु। एवं खलु। आप्त्वव्याघातात् आबन्तत्वं व्याहतम्। एवं खलु। एकादेशनिष्पन्नस्य आकारस्य पूर्वान्तत्वेन आप्त्वव्याघातात् नाम एवम् आप्तत्वस्य व्याघातः जातः नाम तस्य आप्तत्वं नष्टं। कथयति आबन्तत्वं व्याहतं नाम तस्य आप्तत्वस्य व्याघातः एव जातः, तर्हि आबन्तत्वमेव तस्य नास्ति खलु अधुना तु, वा न वा? कथयति न च परादित्वेन आबन्तत्वम् अपि इति वाच्यं। नाम तत्र पूर्वस्य अन्तवद्भावः यदि कृतः तर्हि आबन्तत्वं यदि नास्ति, आबन्तत्वमेव नास्ति इति भवता उच्यमानमस्ति, तर्हि भवतु। भवान् पूर्वान्तवद्भावम् अत्र स्वीकृतवान्, वयं परादिवद्भावं स्वीकुर्मः। एकादेशः परादिवद्भावं सम्प्राप्य अत्र परः कः आ, तर्हि परादिवद्भावः अत्र यदि कृतः तर्हि एकादेशः इदानीं परादिवत् सञ्जातः, तर्हि आबन्तत्वम् अस्य इदानीं लभ्यते एव। परन्तु तथा न वक्तव्यं, तदेव उच्यते किं न च परादित्वेन आबन्तत्वम् अपि इति आबन्तत्वम् अपि अस्ति इति वाच्यम् इति न वक्तव्यम्। आबन्तत्वम् अपि इति वाच्यं न च वाच्यम् इति अन्वयः। कुतः उभयतः आश्रयणे नान्तादिवत् इति निषेधः इति चेत् सत्यं खलु। नाम उभयतः आश्रयणे नाम एकस्मिन्नेव समये अस्माभिः अथवा पूर्वान्तवद्भावः एव आश्रयितुं शक्यते अथवा परादिवद्भावः एव आश्रयितुं शक्यते इति पूर्वमपि अस्माभिः पठितमासीत् अन्तादिवच्च इत्यत्र। एवं खलु। अतः पूर्वान्तवद्भावः आश्रितश्चेत् परादिवद्भावः एकस्मिन्नेव प्रयोगे एकस्मिन्नेव समये एकस्मिन्नेव स्थले आश्रयितुं न शक्यः। एवं खलु। उभयतः आश्रयणे नाम उभयतः नाम परादिवत्वेनापि पूर्वान्तवत्वेनापि। एवं खलु। उभयतः आश्रयणे नान्तादिवत् नाम अन्तादिवच्च इति न प्रवर्तते इति निषेधात् इति चेत् सत्यं। नाम यदि नाम परादिवद्भावः अत्र न सम्भवति तर्हि तु सा समस्या अस्ति एव, अस्य आबन्धत्वं न भवति। पूर्वान्तवद्भावः एव यदि तर्हि आबन्धत्वम् अस्य न भवति, वा न वा? कथयति सत्यं नाम सत्यं भवता आक्षिप्तं तदेव अग्रे कथयति लिङ्गविशिष्टपरिभाषया आबन्तस्य सर्वनामत्वम् इति, वा न वा? नाम आबन्तत्वं यदि अस्य नास्ति तदेव उपरि उक्तं खलु यत् आकारस्य पूर्वान्तवत्वे आप्तव्याघातात् आबन्तत्वं व्याहतं नाम अस्य आबन्तत्वमेव नास्ति। तस्मात् नाम आबन्तः यः वर्तते तस्यापि अस्माभिः तत्र सर्वनामसंज्ञा खलु प्रतिपादनीया वर्तते। तर्हि तत्र उच्यते लिङ्गविशिष्टपरिभाषया प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति। आबन्तस्य सर्वनामत्वम् आबन्तत्वं तु परादिवद्भावेन इत्याहुः इति। एवं खलु। नाम लिङ्गविशिष्टपरिभाषा प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति एतया परिभाषया आबन्तस्य एव सर्वनामत्वं तत्र भवति। तेन अपि च आबन्तत्वम् अत्र परादिवद्भावेन आश्रयितुं शक्यः इति कथयन्ति। परन्तु पूर्वं यः पक्षः एतेन उपस्थापितः व्याख्यात्रा नाम एकस्मिन्नेव समये उभयतः आश्रयणं न सम्भवति।
उभयत आश्रयेण नान्तादिवत् इति। समीचीनं। तर्हि तत्र नाम एकस्मिन्नेव समये एकस्मिन्नेव समये पूर्वान्तवद्भावः अथवा परादिवद्भावः आश्रयितुं न शक्यते, अङ्गीक्रियते। परन्तु पूर्वान्तवद्भावः इत्यत्र पूर्वान्तवद्भावः अस्माभिः किमर्थः अत्र स्वीकृतः? आमिसर्वनाम्नः सुट् इत्यनेन सुडागमः भवतु अस्य अदन्तत्वात्। समीचीनं। तत्कार्यं यदि सम्पन्नं ततः परतः अस्य सर्वनामत्वसम्पादनाय परादिवद्भावाश्रयणं कर्तुं शक्यते इति कथयन्ति केचन। इत्येव कथयन् अस्ति, परादिवद्भावेन इत्याहुः। समीचीनं। परन्तु प्रकृते लिङ्गविशिष्टपरिभाषया आवन्तत्वस्य सर्वनामत्वम् अत्र उच्यमानं वर्तते इति कश्चन पक्षः पूर्वमुपस्थापितः। परन्तु पश्चादेतद् व्याख्याता कथयन् अस्ति यत् आवन्तत्वस्य परादिवद्भावेन इत्याहुः। तथा चेत् तर्हि तु आमां सत्यम्, आवन्तत्वस्य परादिवद्भावेन यदि सर्वनामत्वं वक्तव्यं तर्हि लिङ्गविशिष्टपरिभाषायाः अपेक्षा का इति मम जिज्ञासा जायते अत्र। यदि आदौ तु पूर्वं कथयन् अस्ति व्याख्याता यत् उभयतः आश्रयेण नान्तादिवत्, एवं खलु? उभयतः आश्रयणे अन्तादिवच्च इति सूत्रं न प्रवर्तते। परन्तु पश्चात् लिङ्गविशिष्टपरिभाषायाः चर्चां कृत्वा ततः परं पुनः कथयन् अस्ति यत् परादिवद्भावेन आवन्तत्वं। का वा अपेक्षा? नाम सिद्धान्तस्य एतेन विवरणेन सिद्धान्ते एकरूपता न दृश्यमाना वर्तते। अथवा उभयतः आश्रयेण नान्तादिवत् इत्येव वक्तव्यं। परादिवद्भावः न भवति अत्र, सकृत् पूर्वान्तवद्भावः स्वीकृतश्चेत् पर्याप्तं। तदनन्तरं लिङ्गविशिष्टपरिभाषया अस्य आवन्तस्य सर्वनामत्वं वक्तव्यम्। परादिवद्भावस्य तर्हि अपेक्षा का वा न वा? तर्हि प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्येव पुरस्कृत्य तत्र सर्वनामत्वं वक्तव्यम्। ततः पुनः यदुक्तम् आवन्तत्वस्य तु परादिवद्भावेन किं सर्वनामत्वम् इति यद् उच्यमानं वर्तते तस्य वचनस्य अपेक्षा अस्ति वा इति प्रश्नः उत्पद्यते। यतः पूर्वं कश्चन आक्षेपः कृतः वर्तते खलु। अतः कथमेवं वक्तुं शक्यते पुनः आवन्तत्वस्य परादिवद्भावेन इति आहुः? तर्हि अन्ये केचन तथा वदन्ति इति वा समन्वयनम् अत्र कर्तव्यम् इति अहं चिन्तयामि। आवन्तत्वं तु अत्र परादिवद्भावेन लभ्यते, परन्तु अन्ये तथा यदि वदन्ति तर्हि उभयतः आश्रयेण नान्तादिवत् इति यः निषेधः तस्य का गतिः इत्यपि द्रष्टव्यम्। अथवा सः निषेधः वैकल्पिकः वा अथवा अनित्यो वा इत्यपि अत्र द्रष्टव्यम्। समीचीनं। सद्यः तु अत्र अस्माभिः तत्र निरभ्रमतायै इदं मनसि स्थापनीयं यत् पूर्वान्तपदभावेन तत्र सर्वा शब्दः सर्वशब्दवदपि भवति इति कृत्वा अस्य आवन्तस्य अकारान्तत्वं पूर्वान्तपदभावेन आश्रित्य सुडागमः वक्तव्यः। समीचीनं। लिङ्गविशिष्टपरिभाषया च अस्य आवन्तत्वमेव शब्दस्य मन्तव्यम्। तत् किमर्थं? यथा आवन्तस्य अस्य सर्वनामत्वं यथा स्यात्, एवं खलु। आवन्तस्य अस्य सर्वनामत्वम् अपि यथा स्यात्। यतः व्यवहारपक्षे तु तत्र आवन्तः एव शब्दः गृहीतः खलु भविष्यति, एवं खलु। अपि च पूर्वान्तवद्भावेनापि वस्तुतः सर्वनामत्वं सिद्ध्यति खलु। यतः सर्वशब्दः तत्र मूलतः पठितः वर्तते।
अतः योऽयमेकादेशः स पूर्वस्य अन्तवद् यदा जातः तदापि सर्वनामत्वं तस्य अस्ति एव खलु। तदा लिङ्गविशिष्टे तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्यस्याः वचनस्यापि कथनस्य अपेक्षा अथवा आवश्यकता चिन्तनीया, सापि आवश्यकता चिन्तनीया। समीचीनं। तर्हि परन्तु सद्यः सर्वमपि विवरणं पठित्वा अथवा केवलं यदि मूलमेव पश्यामः, यत् एकादेशस्य पूर्वान्तवद्वेन ग्रहणात् आमि सर्वनाम्नः इति सुट्, तर्हि तु पूर्वान्तवद् ग्रहणेन एव तत्र अस्माभिः वस्तुतः अत्र अकारान्तत्वमपि सम्पादनीयं, यतः पूर्वः तत्र वर्तते अकारः, सर्व आ इत्यवस्थायां सर्व इत्यत्र अकारः वर्तते। पूर्वान्तवत्वेन सर्व इति शब्दः यदि लब्धः तर्हि सर्वनामसंज्ञायाः प्रतिपादने अपि तत्र क्लेशः नास्ति। आम्, तत्र सर्वनाम्नः स्याढ्रस्वश्च इति यदुक्तं, तादृशस्थलेषु यत्र परन्तु चतुर्थीविभक्तेः एकवचने अपि तत्र पूर्वान्तवद्भावः भवितुम् अर्हति एव खलु। यतोहि सवर्णदीर्घः तत्रापि जातः वर्तते, अतः पूर्वान्तवद्भावेन तत्रापि सर्वनामसंज्ञा अपि वक्तुं शक्यते सर्व इत्यस्य। समीचीनं। लिङ्गविशिष्टपरिभाषा तु अस्ति एव। अतः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति अनया परिभाषया तत्र आवन्तस्यापि ग्रहणं तु भविष्यत्येव, तत्र तु संशयः एव नास्ति। समीचीनं भवतु। एवं तर्हि किमुक्तं मूले आमि सर्वनाम्नः इति सुट् सर्वासां, तर्हि सर्वा आम् इत्यस्य सुडागमः सर्वा स् आम् मेलनेन सर्वासाम् इति तत्र सिद्धं भवति। सम्यक्। ततश्च तत्र षष्ठीविभक्तेः एकवचनस्य क्षन्तव्यः, सप्तमीविभक्तेः एकवचनस्य अग्रे प्रसङ्गः वर्तते। तत्र प्रयोगः अस्ति सर्वस्यां, मूले उक्तः सर्वस्याम् इति। तत्र व्याख्याता कथयति ङौ सर्वा इति स्थिते ङेरां नद्यां निभ्यः इति आम्, नाम ङेः स्थाने आम् इति भवति। का स्थितिः? सर्वा आम्। ततः सुटं बाधित्वा परत्वात् स्यात्, एवं खलु। आमि सर्वनाम्नः सुट् इत्यनेन सुट् प्राप्यमाणः आसीत्, परन्तु परत्वात् तत्र आमि तत्र सर्वनाम्नः स्याढ्रस्वश्च इत्यनेन सूत्रेण स्याडेव भवति। समीचीनं। ततश्च कुतः स्याडेव? यतः ङित् अस्ति परतः, अतः ङितः सन्दर्भे स्याडेव अत्र भविष्यति। अतः का स्थितिः जायते? तेन ह्रस्वः अपि भवति खलु। सर्व, तदेव व्याख्याता अपि कथयन् अस्ति, ह्रस्वश्च अर्थात् सर्व स्या आम्, एवं किल। ततः सवर्णदीर्घः सर्वस्यां मेलनेन सर्वस्याम् इति सिद्धं भवति। समीचीनम्। अग्रे कथयति सकृद्गतिन्यायान् न पुनः सुट् इति। एवं खलु। नाम सकृद्विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति कश्चन न्यायः वर्तते। नाम विप्रतिषेधे सति यस्य बाधः कृतः तस्य बाधः जातः, तावदेव, तस्य पुनः प्रवृत्तिः न भवति। अतः अत्र विद्यमानः नाम एकवारं स्याट् जातः, तदनन्तरं सर्वस्याम् इति जातं, सर्वस्या आम् इति स्थितौ पुनः सुडागमः। नाम सुट् कथयति अहम् आगच्छेयम्, आमः सुट्त्वेन तत्र भवेयम्। तथा चेत् सर्वस्या स् आम्, सर्वस्यासाम् इति अनिष्टं रूपं भवति स्म। परन्तु सकृतगतिन्यायः नाम सकृतविप्रतिषेधे यद्बाधितं तद्बाधितमेव। नाम तुल्यबलविरोधे सति सकृत् नाम एकवारं यः बाधितः सः बाधितः, तस्य पुनः प्रवृत्तिः न भवति इति न्यायेन पुनः सुडागमः च अत्र न भवति इति भावः। सम्यक् सर्वस्याम् इति रूपं सिद्धम्।
द्विवचने षष्ठीद्विवचने यथा रूपं साधितं सर्वयोः तद्वत् अत्रापि द्विवचने सर्वयोः इति रूपं साधनीयम्। समीचीनम्। अतः सर्वा ओस् आङिचापः इत्यनेन एत्वं सर्वे ओस् एचोयवायावः इत्यनेन अयादेशः सर्वय ओस् सर्वयोस् सस्य ऋतुविसर्गे सति सर्वयोः इति रूपं तत्र सिद्धं भवति। सम्यक्। बहुवचने सुप् इति प्रत्ययः तस्य सु अवशिष्यते। सर्वासु निमित्ताभावात् षत्वम् आदेशप्रत्यययोः इत्यनेन तत्र न भवति इति भावः। समीचीनम्। इति सर्वा इति आकारान्तस्त्रीलिङ्गविषये कश्चन विशेषः अत्र भवति। अग्रे व्याख्याता इङ्गितं करोति एवमिति। मूले पश्यन्तु। एवं विश्वादयोऽप्याबन्ताः। सर्वविश्व उभयडतरडतम एवं रीत्या पठ्यन्ते खलु शब्दाः। अतः विश्वा तत्रापि विश्वशब्दात् टाप् यदि क्रियते विश्वा इति सिद्ध्यति। अतः तेऽपि एवमेव भवन्ति, नाम तेषां रूपाणि अपि इत्थमेव भवन्ति इति भावः। व्याख्याता कथयति सर्वादिगणपठितविश्वादयः आवन्तत्वं प्राप्ताः सर्वाशब्दवदित्यर्थः। ये केऽपि विश्वादयः शब्दाः तत्र पठिताः वर्तन्ते, ये आप प्रत्ययं प्राप्तवन्तः भवन्ति, नाम यैः आप प्रत्ययः भवति, आबन्ताः च ते शब्दाः ये सिद्धाः भवन्ति, ते सर्वेपि सर्वाशब्दवदेव साधनीयाः। विश्वा विश्वे विश्वाः इत्यादीनि अन्यानि अपि रूपाणि अन्येषाम् आबन्तानां सर्वादिगणे पठितानाम् आबन्तानां गणेभ्यः आप् प्रत्यये सति आबन्ताः ये सिद्ध्यन्ति तेषाम् इति भावः। तेषामपि सर्वा इति शब्दवत् रूपाणि ज्ञातव्यानि ज्ञेयानि इति भावः। समीचीनम्। इति अयं कश्चन विशेषः अत्र वर्तते। अपि च अन्ये शब्दाः पश्यन्तु। उभशब्दात् उभा, कतर कतरा, कतम कतम, अन्य अन्य, अन्यतर अन्य, इतर इतर, नेम नेम, सम सम, सिम सिम, पूर्व पूर्व, परा पर परा, अवर अवर, दक्षिण दक्षिण, उत्तर उत्तर, अपर अपर, अधर अधर, स्व स्व, अन्तर अन्तर, एक एक। एतेषु सर्वेष्वपि शब्देषु तत्र टावन्तरूपाणि यानि यानि अथवा आबन्तरूपाणि यानि यानि सन्ति तानि सर्वाणि अपि सर्वाशब्दवदेव भवन्ति इति भावः। समीचीनम्। ततः अत्र अधुना अग्रे अग्रिमं सूत्रं प्रति वयं गच्छामः। सूत्रस्य तत्र अवतरणिकां कथयन् व्याख्याता प्रस्तौति। कथयति उत्तरस्याश्च पूर्वस्याश्च दिशोः यदन्तरालं तद् उत्तरपूर्वा इत्युच्यते। आदौ इदमेव अत्र अवगच्छामः। उत्तरपूर्वा इत्यस्य रूपस्य सिद्धिः कथं भवति, तस्य रूपसिद्धेः ज्ञानं नितान्तम् अपेक्षितं वर्तते। ततः परमेव अत्र विषयस्य अवगमनं सिद्ध्यति, सम्भवति। समीचीनं। तत्र किमुक्तवान्, विग्रहं किम् उक्तवान्, उत्तरस्याश्च पूर्वस्याश्च दिशोः यत् अन्तरालम्। अस्मिन् अर्थे उत्तरपूर्वा इति शब्दः सिद्ध्यति। तत्र समासः अस्ति उत्तरपूर्वा इत्यत्र। तस्य विग्रहः एवमेव, कः यः दर्शितः, कथम् उत्तरस्याश्च पूर्वस्याश्च दिशः यत् अन्तरालं भवति।
समीचीनं। नाम अनयोः द्वयोः अपि दिशोः मध्ये यत् अन्तरालम् अस्ति, नाम यः भागः वर्तते सः भागविशेषः, नाम उत्तरादिग् वर्तते, पूर्वाच दिग् वर्तते, तयोः उभयोः मध्ये यावान् भागः वर्तते, अन्तरालः नाम भागविशेषः अथवा स्थानविशेषः यः वर्तते, सः स्थानविशेषः उत्तरपूर्वा इत्युच्यते। तत्र वयं तत् समासेषु बहुव्रीहिसमासं यदा पठिष्यामः तदा तत्र एकं सूत्रमागमिष्यति दिङ्नामान्यन्तराले। त्रिचतुर्षु बहुव्रीहिसमासविधायकेषु सूत्रेषु अन्यतमम् इदं सूत्रं भवति दिङ्नामान्यन्तराले इति। तत्र तेन सूत्रेण उच्यते दिङ्नामानि सुबन्तानि अन्तराले वाच्ये समस्यन्ते, बहुव्रीहिश्च समासः सः भवति। दिङ्नामानि नाम दिशां नामानि। तर्हि उत्तरा इति दिशः नाम एव वर्तते, पूर्वा इत्यपि दिशः एव नाम वर्तते, अतः तयोः यदन्तरालं भवति तद् तत्र उत्तरपूर्वा इत्युच्यते इति भावः। समीचीनं। तर्हि तत्र उक्तं बहुव्रीहिविशेषः नाम अयं बहुव्रीहिसमासः भवति इति मूले उक्तं। सम्यक्, एतद् अवश्यं ज्ञातव्यं। दिङ्नामान्यन्तराले इत्यस्य च सूत्रार्थः अपि सम्यक् सरलतया अथवा सामान्यतया अवश्यं ज्ञातव्यः, यदि एतत् सूत्रम् अग्रे अवगन्तव्यम्, अस्य अर्थः, उदाहरणानि प्रत्युदाहरणानि च यदि अवगन्तव्यानि ससिद्धान्तं तर्हि। अतः एव व्याख्यात्रा अतीव कौशलेन दिङ्नामान्यन्तराले इत्यस्य प्रसङ्गः आदौ उपस्थापितः, तस्य उदाहरणमपि आदौ प्रदत्तम्। कथयति तत्र विशेषं दर्शयितुमाह, नाम दिङ्नामान्यन्तराले इत्यनेन सूत्रेण उत्तरपूर्वा इत्यादीनि यानि उदाहरणानि सिद्ध्यन्ति, तत्र उत्तरपूर्वा इति यः अयं शब्दः वर्तते अथवा एतादृशः अन्यः यः कश्चन शब्दः भवति यस्मिन् सर्वादिगणे पठितः शब्दः अन्तर्भूतः भवति, ततः तत्र नाम तस्मात् नाम तत्र कश्चन विशेषः वर्तते, सर्वनामसंज्ञाविषयः कश्चन विशेषः तत्र वर्तते। अतः तं विशेषं दर्शयितुम् अत्र कथयति। किं कथयति चेत् विभाषादिक्समासे बहुव्रीहौ इत्यस्ति। समीचीनं। तत्र सूत्रे अस्मिन् त्रीणि पदानि भवन्ति। विभाषा इति एकं पदं भवति, प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं। दिक्समासे इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। बहुव्रीहौ इति इत्यपि सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। त्रीणि पदानि अस्मिन् सूत्रे वर्तन्ते इत्युक्तमेव। ततः प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तदस्ति द्रष्टव्यम्। अग्रे कथयति व्याख्याता, सर्वादीनि इत्यतः सर्वनामग्रहणम् अनुवर्तते। सर्वादीनि सर्वनामानि इत्यतः सर्वनाम इत्यनुवर्तते। सर्वनाम इत्यस्य शब्दस्य ग्रहणम् अत्र भवति इति भावः। तदाह अत्रेति नाम तावदेव अत्र अनुवर्तते, अतः सूत्रार्थः अत्र ज्ञातव्यः। परन्तु सूत्रार्थः ज्ञानात् पूर्वम् अस्य विग्रहः मया न कृतः, विग्रहम् अपि एकवारं कुर्मः। दिक्समासे दिशां समासः दिक्समासः, तस्मिन् दिक्समासे, समीचीनं, नाम दिशां समासो नाम दिग्वाचकशब्दानां समासः इति भावः। सः दिक्समासः इत्युच्यते। यथा उत्तरपूर्व इत्यत्र दिक्समासः एव अस्ति खलु, दिङ्नामान्यन्तराले इत्यनेन तत्र दिक्समासः क्रियते। स च दिक्समासः बहुव्रीहिविशेषः वर्तते, नाम सः बहुव्रीहिकोटौ अन्तर्भवति इति भावः। समीचीनं। तदाह अत्रेति मूले पश्यन्तु। अत्र सर्वनामता वा स्यात् इत्युच्यते। अत्र नाम क्व कथयति व्याख्याता, दिक्समासे इत्यर्थः। दिक्समासे सर्वनामता
विकल्पेन भवति इति। ततः न बहुव्रीहौ कथयति इति अलौकिकविग्रहवाक्ये नित्यनिषेधे प्राप्ते विकल्पार्थकम् इति केचित्। सूत्रार्थः अस्माभिः ज्ञातः, मूले उक्तः एव सर्वनाम नाम दिक्समासे विकल्पेन बहुव्रीहेः भेदविशेषः दिक्समासः, तत्र विकल्पेन सर्वनामसंज्ञा भवति इत्युक्तम्। परन्तु केचन किं कथयन्ति, नाम न बहुव्रीहौ इति सूत्रं पूर्वम् अस्माभिः पठितं। त्वत्कपितृकः मत्कपितृकः तुकत्पितृकः मकत्पितृकः इति मतभेदेन द्विविधं रूपं तत्र, द्विविधानि रूपाणि तत्र दृष्टानि। अतः नाम बहुव्रीहौ इत्यनेन अलौकिकविग्रहवाक्ये सर्वनामसंज्ञायाः नित्यतया निषेधः प्राप्तः आसीत्। यतः तेन तत्र अस्माभिः तथैव पठितं, बहुव्रीहौ चिकीर्षिते सर्वनामसंज्ञा न स्यात् इति खलु उक्तम्। अलौकिकविग्रहवाक्ये एव सर्वनामसंज्ञायाः निषेधः क्रियते स्म इति विस्तरेण तत्र अस्माभिः पठितम् अजन्तपुल्लिङ्गप्रकरणे। तत्र कथयति नित्यनिषेधे प्राप्ते विकल्पार्थम् इति केचित्। नाम इदं सूत्रं विकल्पार्थं भवति इति केचन कथयन्ति इति भावः। अग्रे गौणत्वात् अप्राप्ते विभाषा इयम् इत्यन्ये। नाम बहुव्रीहेः गौणत्वं भवति, अतः सर्वनामसंज्ञा एव न प्राप्नोति, अतः सर्वनामसंज्ञायाम् अप्राप्तायां विकल्पेन सर्वनामसंज्ञा भवतु, अतः एषा विभाषा वर्तते इति अन्ये कथयन्ति केचन आचार्याः। अत्र तु ग्रन्थकारेण तादृशं मतं पुरस्कृत्य किमपि न उक्तं, साक्षात् मूले उक्तम्। अत्र सर्वनामसंज्ञा सर्वनामता नाम सर्वनामसंज्ञा इत्येव अर्थः। वा स्यात् विकल्पेन स्यात् इत्यर्थः। समीचीनम्। कथयति अग्रे सर्वनामत्वपक्षे उदाहरति। सर्वनामत्वपक्षे उदाहरणं प्रस्तौति इति भावः। किम् उत्तरपूर्वस्यै इति दिक्समासः तु अत्र अस्त्येव, सः कथं वर्तते, दिक्समासः तत्र विग्रहादिः कथं वर्तते इति सर्वं पूर्वमुक्तमेव। उत्तरस्याश्च पूर्वस्याश्च दिशोः यदन्तरारं सा उत्तरपूर्वा दिक् इति उक्तमेव। ततः उत्तरपूर्वस्यै इति उदाहृतमेव। कथयति अग्रे स्याढ्रस्वौ, तर्हि उत्तरपूर्वा इति मूलशब्दः सिद्धः भवति खलु। तत्र नैव, वस्तुतः उत्तरापूर्वा इति भवति, एवं किल। समासानन्तरम् उत्तरापूर्वा इति भवति। ततः तत्र सर्वनाम्नः वृत्तिमात्रे पुंवदभावः भवति इति एकेन वार्तिकेन अत्र पुंवदभावः भवति। नाम पूर्वपदं यद् वर्तते तस्य पुंवत्वं भवति। उत्तरा इति अस्ति, तस्य उत्तर इति रूपेण श्रवणं भवति। तदपि व्याख्याता अत्रैव कथयिष्यति अचिरेण। सम्यक्। आन्तरिका स्थितिः जाता। उत्तरपूर्वा चतुर्थी अस्ति एषा। उत्तरपूर्वा ज्ञे, इतः प्राक्तनानि रूपाणि सर्वाशब्दपदेव ज्ञेयानि, तत्र अन्यः विशेषः नास्ति। समीचीनम्। अतः उत्तरपूर्वा ज्ञे, उत्तरपूर्वा ए, स्याडागमः सर्वनाम्नः स्याढ्रस्वश्च इत्यनेन उत्तरपूर्वा स्या ए। उत्तरपूर्वा इत्यत्र ह्रस्वः, उत्तरपूर्वा स्या ए वृद्धिः, उत्तरपूर्वस्यै मेलनेन उत्तरपूर्वस्यै इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः विकल्पेन खलु, अतः पक्षे उत्तरपूर्वा यै। कथयति सर्वनामत्वाभावपक्षे याट्, यतः तत्र रमा यै इत्यत्र याडापः इत्यनेन याड् खलु विहितः ङिताम्, अतः तत्र याडेव भवति तावदेव। अतः उत्तरपूर्वा यै इति च रूपं तत्र भवति।
समीचीनम् इति चतुर्थीविभक्तेः एकवचनस्य रूपमत्र प्रदत्तम्। एवं खलु। अपि च उत्तरस्याश्च पूर्वस्याश्च दिशोः यद् अन्तरालं सा उत्तरपूर्वा इत्युच्यते। नाम समग्रम् अन्तरालम् उत्तरपूर्वा इत्युच्यते। तयोः दिशोः मध्ये अन्तरालद्वयं यदि अस्ति, तस्य द्विधा यदि विभागः उच्यमानः अस्ति तर्हि द्विवचनमपि स्यात्। बहुत्वेन यदि अन्तरालं विवक्षितं तर्हि बहुवचनमपि कदाचित् स्यात्। ते प्रयोगाः द्रष्टव्याः। परन्तु सद्यः सत्यं सन्ति ते प्रयोगाः। अतः व्याख्यात्रा अग्रे अपि प्रयोगाः बहुवचने अपि उदाह्रियमाणाः वर्तन्ते अतः कृत्वा। तर्हि तु उत्तरपूर्वा उत्तरपूर्वे उत्तरपूर्वाः इत्यादीनि रूपाणि सर्वाणि अपि अत्र वक्तव्यानि। अग्रे अधुना पञ्चम्याः एकवचनस्य रूपं कथयति अग्रे। उत्तरपूर्वस्याः उत्तरपूर्वायाः तत्रापि एवमेव सर्वनामसंज्ञापक्षे नाम विभाषा दिक्समासे बहुव्रीहिः इत्यनेन विकल्पेन खलु सर्वनामसंज्ञा। अतः सर्वनामसंज्ञायाः पक्षे स्याडागमः सवर्णदीर्घः ह्रस्वश्च एवं खलु। अतः पूर्वस्यास् सस्य ऋत्वविसर्गे सति उत्तरपूर्वस्याः इति रूपं सिद्धं भवति। सर्वनाम्नः अभावः यस्मिन् पक्षे तत्र तु याडागमः एव ङितः। अतः उत्तरपूर्वा या अस् उत्तरपूर्वायास् सस्य ऋत्वविसर्गे सति उत्तरपूर्वायाः इति रूपं भवति। षष्ठ्यामपि रूपाणि समानानि। उत्तरपूर्वस्याः उत्तरपूर्वायाः बहुवचने कथयति। षष्ठी बहुवचने विशेषः अस्ति। अतः तत्र व्याख्याता कथयति किम् उत्तरपूर्वासाम् उत्तरपूर्वाणाम्। तत्र तदेव सर्वनामसंज्ञापक्षे आमि सर्वनाम्नः सुट् इत्यनेन सुडागमः। अतः उत्तरपूर्वासाम् इति रूपं सिद्ध्यति। यस्मिन् पक्षे सर्वनामसंज्ञा नास्ति तत्र रमाणाम् इति वत् उत्तरपूर्वाणाम् इति प्रयोगः सिद्धः भवति। तावदेव। एवमेव च सप्तम्यां नाम यत्र यत्र ङीतविभक्तिः परतः वर्तते अथवा यत्र यत्र विशेषः अस्ति तत्र तत्रत्यानि एव रूपाणि ग्रन्थकारः कथयन् अस्ति। कथयति उत्तरपूर्वस्याम् उत्तरपूर्वायां तत्रापि तदेव ङेः आम् तस्य स्याडागमः अपि च ह्रस्वः अपि भवति। आमि तत्र सर्वनाम्नः स्याट् ह्रस्वश्च इत्यनेन अतः उत्तरपूर्वस्या आम् सवर्णदीर्घेण उत्तरपूर्वस्याम् इति रूपं सिद्धं भवति। यत्र तु यस्मिन् पक्षे सर्वनामसंज्ञा नास्ति तत्र तु उत्तरपूर्वायाम् इत्येव। तत्र तु याडापः इत्यनेन याडागमः एव। अतः उत्तरपूर्वायाम् उत्तरपूर्वाया आम् उत्तरपूर्वायाम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे कथयति सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इति मात्रग्रहणात् एकं वार्तिकमस्ति। इदं वार्तिकम् अग्रे आगमिष्यति समासेषु पठिष्यते। सर्वनामशब्दानां वृत्तिमात्रे वृत्तयः च पञ्च कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः व्याकरणपञ्चवृत्तयः भवन्ति। एवं खलु। तर्हि वृत्तिमात्रे प्रकृतेपि समासः तु अस्ति एव। उत्तरा अपि च पूर्वा इत्यनयोः समासः कृतः वर्तते। कथयति इति मात्रग्रहणात् सम्प्रति असर्वनामत्वे अपि पूर्वपदस्य पुंवत्वम् इति। सर्वनामत्वपक्षे तु पुंवत्वं भवत्येव, परन्तु यत्र सर्वनामत्वं नास्ति यस्मिन् पक्षे यतः विकल्पेन खलु सर्वनामत्वम् उच्यमानं वर्तते केन विभाषादिकसमासे बहुव्रीहौ इत्यनेन। तर्हि यस्मिन् पक्षे अनयोः सर्वनामत्वमेव नास्ति पूर्वोत्तरपदयोः उत्तरापूर्वा इत्यनयोः ययोः समासः कृतः वर्तते दिङ्समासः ययोः कृतः वर्तते तर्हि तत्र समासाभावपक्षे तु उत्तरपूर्वस्यै इति न श्रूयते, उत्तरापूर्वस्यै इति श्रूयते। नाम पूर्वपदस्य सर्वनाम्नः वृत्तिमात्रे पुंवद्भावेन पुंवत्वं न स्यात्। अतः तत्र युक्तिः दर्शिता वर्तते। मात्रग्रहणात् नाम तत्र मात्रग्रहणात् सम्प्रति असर्वनामत्वे अपि
नाम मात्रग्रहणात् ये सर्वनामशब्दाः वर्तन्ते ते विकल्पपक्षे यत्र सर्वनामत्वं प्राप्तवन्तः भवन्ति तस्मिन् पक्षे अपि पुंवद्भावः भवतु इति तदर्थं तत्र मात्रग्रहणं ज्ञापकं भवति। मात्रग्रहणबलेन तत्र सर्वनामपक्षे अपि तत्र पुंवद्भावः साध्यते इति भावः। सम्यक्। एतावान् विषयः अद्य भवतु। अत्र इतोपि पठनीयः अस्ति विशेषः। तं वयं गतविषयं स्मृत्वा अग्रे श्वः पठिष्यामः, अग्रिमपाठे पठिष्यामः। अद्य अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अजन्तस्त्रीलिङ्गप्रकरणस्य अस्माकं क्रमे तत्र द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।